सर्वलिङ्गग्रस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्ममां भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमो सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवम् नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ऋतगं सत्यं परब्रह्मं पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु कर्तो वै रुद्रस्तस्मै नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय प्रचेतसे मीढुष्टमाय तव्यसे वोचे मशन्तमगं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु।
जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः पर्षदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शय्यो विश्वानिनो दुर्गः जातवेदः सिन्धुन्ननाव दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यवितातनूनाम् ऋतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सदस्तात् सनः परिषदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वांसा आग्ने तनुवं विप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजोनिषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवील्लोकह्यमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवौतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या वैषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्याया तव तयानो रुद्रमृडया। या ते रुद्र शिवा तनूरघोरा पापकाशिनी। तयानस्तनुभाषन्तमया गिरिशन्ताभिषाकशीः। यामिषुङ्गिरिशन्तहस्ते विभर्ष्यस्तवे। शिवाङ्गिरिद्रताङ्घुरुमाहि गुंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगत यक्ष्मगं सुमना असत्। अद्यवो ददति भक्ता प्रथमो दैव्योऽभिषक्। अहिगुश्च सर्वान् जम्बयन् सर्वाश्चयातु धान्यः। असव्यस्ताम्रो अरुण उदपप्रस्स मङ्गलः। ये क्षेमागं रुद्रा अपितो दिक्षु श्रिता सहस्रशो वैशाखं हेडयीमहे। असौर्यो वसर्पति नीलग्रीवो विलोहितः। उदैनं गोपादृशन्नदृशन्नुदहार्यः। उदैनं विश्वाभूतानि सदृष्टो मृडयाति नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीधुषे। अतो ये अस्य सत्त्वानोहन्तेभ्यो करन्नमः। प्रमुञ्चदन्मनस्त्वमुभयोराग्नियोज्यां। याश्च ते हस्तैषवः पराता भगवो वपा। अवतत्यतनुस्त्वगं सहस्राक्षशतेषु ते। निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विज्यं तनुकपर्दिनो विशल्यो बाणवागुम् उता। अनेशन्नस्येषवापुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिपूजा। नमस्ते अस्त्वायुधाय नादताय धृष्णवे।
उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अतो यैषुधिस्तवारे अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ शान्ति शान्ति शान्तिः। स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीं महिषाम् गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः।